ततस्तथा स्वाहा। निजपीडार्तिहारी च निज भक्तिष्ठदायकाः निर्मासदेहो नीलश्च निज स्तोत्र बहुप्रियाः स्वाहा। नल स्तोत्र प्रियश्चैव नलराजसुपूजिताः नक्षत्रमण्डलगतो नमतां प्रियकारकाः स्वाहा। ग्रहावरो नीलावपुर्नलकरार्चिताः स्वाहा। नलप्रियानन्दितश्च नलक्षेत्रनिवासकाः नलपाकप्रियश्चैव नलपदभञ्जनक्षमाः स्वाहा। नलसर्वार्तिहारी च नलयनाथमार्थपूजिताः निपाटभिनिवासश्च नलाभीष्टवरप्रदाः स्वाहा। नलतीर्थसकृत स्नान सर्वपीडानिवारकाः नलेशदर्शनस्यासु साम्राज्ये पदवीप्रदाः स्वाहा। नक्षत्रराश्याधिपश्च नीलध्वजविराजिताः नित्ययोगरतश्चैव नवरत्नविभूषिताः स्वाहा। नवधाभच्छदेहश्च नवीकृतजगत्त्रयाः नवग्रहाधिपश्चैव नव अक्षरजपप्रियाः स्वाहा। नवात्मा नवतत्त्व आत्मा नव आत्मा नवचक्रात्मा नवतत्त्वाधिपस्तथा नवोदनप्रियश्चैव नवधान्यप्रियस्तथा स्वाहा। निष्कण्टको निष्पृहश्च निरपेक्षो निरामयः नागराजार्चितपदो नागराजप्रियङ्कराः स्वाहा। नागराजेष्टवर्धो नागाभरणभूषिताः नागेन्द्रगाननितो नानाभरणभूषिताः स्वाहा। नवमित्रस्वरूपश्च नाना आश्चर्यविधायकाः नानादीप अधिकर्ता च नानालिपिसमावृताः स्वाहा। नानारूपजगत्स्रष्टा नानारूपजन आश्रयाः नानालोक अधिपश्चैव नानाभाषाप्रियस्तथा स्वाहा। नानारूप अधिकारी च नवरत्नप्रियस्तथा नानाविचित्रवेषाढ्यो नानाचित्रविधायकाः स्वाहा। नीलजीमूतसङ्कासो नीलमेघसमप्रभा नीलाञ्जनचयप्रख्यो नीलवस्त्रधरप्रियाः स्वाहा। नीचभाषाप्रचारज्ञो नीचस्वल्पफलप्रदाः नानागमविधानज्ञो नानानृपसमावृताः स्वाहा। नानावर्ण आकृतिश्चैव नानावर्णस्वरार्तवाः नागलोकान्तवासी च नक्षत्रत्रयसंयुताः स्वाहा। नभ आदिलोकसम्भूतो नाम स्तोत्र बहुप्रियाः नाम पारायणप्रीतो नाम अर्चनवरप्रदाः स्वाहा। नाम स्तोत्र एकचित्तश्च नानारोगार्तिभञ्जनाः नवग्रह समाराध्यो नवग्रहाभयापहः स्वाहा। नवग्रहासु सम्पूज्यो नानावेदसुरक्षकाः नवग्रहाधीश्वरश्च नवमाणिक्यशोभिताः स्वाहा। नवग्रहमयज्योतिर्नवग्रहवरप्रदाः नवग्रहाणामधिपो नवग्रहासु पीडिताः स्वाहा। नवग्रहाधीश्वरश्च नवमाणिक्यशोभिताः परमात्मा परब्रह्म परम ऐश्वर्यकारणः स्वाहा। प्रपन्नभयहारी च प्रमत्ता सुरशिक्षकाः प्रासहन्तः पङ्गुपादः प्रकाश आत्मा प्रतापवान् स्वाहा। पावनः परिशुद्ध आत्मा पुत्र पौत्र प्रवर्धनाः प्रसन्नात् सर्वसुखदाः प्रसन्ने क्षण एव च स्वाहा। प्रजापत्याः प्रीतिकरः प्रणतेप्सितराज्यदाः प्रजानां जीवहेतुश्च प्राणिनां परिपालकाः स्वाहा। प्राणरूपी प्राणधारी प्रजानां हितकारकाः प्रज्ञाः प्रशान्ताः प्रज्ञावान् प्रजारक्षणदीक्षिताः स्वाहा। प्राविशन्यः प्राणकारी प्रसन्नो उत्सववन्दिताः प्रज्ञानिवासहेतुश्च पुरुषार्थैकसाधनाः स्वाहा। प्रजाकरः प्रातिकूल्यः पिङ्गलाच्छः प्रसन्नधीः प्रपञ्चात्मा प्रसविता पुराणपुरुषोत्तमा स्वाहा। पुराणपुरुषश्चैव पुरोहूता प्रपञ्चधृत प्रतिष्ठिताः प्रीतिकरः प्रियकारी प्रयोजनाः स्वाहा। प्रीतिवान् प्रवस्तुत्याः पुरोरवसमर्चिताः प्रपञ्चकारी पुण्यश्च पुरोहूतसमर्चिताः स्वाहा। पाण्डव आदिषु संसेव्याः प्रणवः पुरुषार्थदाः पयोदसमवर्णश्च पाण्डुपुत्रार्तिभञ्जनाः स्वाहा। पाण्डुपुत्रेष्ठदाता च पाण्डवानां हितङ्कराः पञ्चपाण्डवपुत्राणां सर्वाभीष्टफलप्रदाः स्वाहा। पञ्चपाण्डवपुत्राणां सर्वारिष्टनिवारकाः पाण्डवपुत्रादर्चितश्च पूर्वजश्च प्रपञ्चभृतः स्वाहा। परचक्रप्रभृति च पाण्डवेषु वरप्रदाः परब्रह्मस्वरूपश्च पर आज्ञापरिवर्जिताः स्वाहा।
परात् परः पासहन्तः परमाणुः प्रपञ्चकृत पातङ्गी पुरुषाकारः परसम्मुः समुद्भवाः स्वाहा प्रसन्नात् सर्वसुखदाः प्रपञ्चोद्भव संभवाः प्रसन्नः परमोदारः पर अहङ्कारभञ्जनाः स्वाहा परः परमकारुण्यः परब्रह्ममयस्तथा प्रपन्नभयहारी च प्रणतार्तिहरस्तथा स्वाहा प्रसादकृत प्रपञ्चश्च पराशक्ति समुद्भवाः प्रदानपावनश्चैव प्रशान्तात्मा प्रभाकराः स्वाहा प्रपञ्चात्मा प्रपञ्चोपशमनः पृथ्वीपतिः परशुराम समाराध्यः परशुराम वरप्रदाः स्वाहा परशुराम चिरञ्जीवी प्रदाः परमपावनाः परमहंसस्वरूपश्च परमहंससुपूजिताः स्वाहा पञ्चनक्षत्र अधिपश्च पञ्चनक्षत्रसेविताः प्रपञ्चरक्षितश्चैव प्रपञ्चस्य भयङ्कराः स्वाहा फलदानप्रियश्चैव फलहस्ताः फलप्रदाः फल अभिषेकप्रियश्च फलगुणस्य वरप्रदाः स्वाहा फुटच्छमितपापौघा फलगुणेन प्रपूजिताः फणिराजप्रियश्चैव फुल्लाम्बुजविलोचनाः स्वाहा बलिप्रियो बलिबभुर्ब्रह्म विष्णुभिः ब्रह्म विष्णुभिः स्वरूपश्च ब्रह्मशक्रादिदुर्लभाः स्वाहा वासदृष्ट्या प्रमेयाङ्गो बिभ्रद्कवचकुण्डलाः वासदृष्ट्या प्रमेयाङ्गो बिभ्रद्कवचकुण्डलाः बहुश्रुतो बहुमतिर्ब्रह्मण्यो ब्रह्मणप्रियाः स्वाहा बलप्रमथनो ब्रह्मा बहुरूपो बहुप्रदाः बालार्कदुतिमान् बालो बृहद्वच्छा बृहत्तनुः स्वाहा ब्रह्माण्डभेदकृच्चैव भक्तसर्वार्थसाधकाः भोव्यो भोक्ता भीतिकृच्च भक्त अनुग्रहकारकाः स्वाहा भीषणो भैच्छकारी च भूसुर आदिषु पूजिताः भोग्यभाग्यप्रदश्चैव भस्मीकृतगत्रयाः स्वाहा भयानुको भानुसोनुर्भूतभूषितविग्रहः भासोधृतो भक्तिमतां सुलभो भ्रकुटीमुखः स्वाहा भवभूतगणस्तुत्यो भूतसङ्गसमावृतः भ्राजिष्णुर्भगवान् भीमो भक्ताविष्टवरप्रदाः स्वाहा भवभक्त्येकचित्तश्च भक्तिगीतस्तमोन्मुखः भूतसन्तोषकारी च भक्तानां चित्तशोधनाः स्वाहा भक्तिगम्यो भयहरो भवज्ञो भक्तसुप्रियाः भूतदो भूतकृतभोज्यो भूतात्मा भुवनेश्वराः स्वाहा मन्दो मन्दगतिश्चैव मासमेव प्रपूजिताः मुचकुन्दसमाराध्यो मुचकुन्दो वरप्रदाः स्वाहा मुचकुन्दार्चितपदो महारूपो महायशः महाभोगी महायोगी महाकायो महाप्रभुः स्वाहा महेशो महदैश्वर्यो मन्दार कुसुमप्रियाः महाकतुर्महामानी महाधीरो महाजयः स्वाहा महावीरो महाशान्तो मण्डलस्थो महादुतिः महासुतो महोदारो महनीयो महोदयः स्वाहा मैथिली वरदायी च मार्तण्डस्य द्वितीयजः मैथिली प्रार्थना क्लिप्त दशकण्ठः शिरोपहृत स्वाहा मरामर हराराध्यो महेन्द्र आदिसुरार्चितः महारथो महावेगो मणिरत्नविभूषिताः स्वाहा मेषनीचो महाघोरो महाशौरिर्मनुप्रियाः महादीर्घो महाग्रासो महदैश्वर्यदायकाः स्वाहा महाशुष्को महारुद्रो मुक्तिमार्गप्रदर्शकाः मकरकुम्भ अधिपश्चैव मृकण्डूतनयार्चिताः स्वाहा मंत्राधिष्ठानरूपश्च मल्लिका कुसुमप्रियाः महामन्त्रस्वरूपश्च महायंत्र स्थितस्तथा स्वाहा महाप्रकाश दिव्य आत्मा महादेव प्रियस्तथा महाबलिसमाराध्यो महर्षिगणपूजिताः स्वाहा मंदचारी महामायी मा सदान प्रियस्तथा मा सोदन प्रीतिचित्तो महाशक्तिर्महागुणः स्वाहा यशस्करो योगदाता यज्ञयांगोपयुगंधरः योगी योग्यश्च याम्यश्च योगरूपी योगाधिपः स्वाहा यज्ञभृद्यजमानश्च योगो योगविदाम्बरः यक्षराक्षसवेतालकुसुमाण्डादिप्रपूजिताः स्वाहा यमप्रत्यदेवश्च युगपदभोगदायकः योगप्रियो योगयुक्तो योगरूपो योगान्तकृतः स्वाहा रघुवंशसमाराध्यो रौद्रो रौद्राकृतिस्तथा रघुनंदन सल्लापो रघु प्रोक्त जप प्रियाः स्वाहा रुद्ररूपी रथारूढ़ो राघवेष्टवरप्रदाः रथि रौद्राधिकारी च राघवेण समर्चिताः स्वाहा रोषा सर्वस्वहारी च राघवेण सुपूजिताः रासिद्व्याधिपश्चैव रघुभिः परपूजिताः स्वाहा
राज्यभूपाकरश्चैव राजेन्द्रवन्दिताः रत्नकेयूरभूषाढ्यो रमानन्दनवन्दिताः स्वाहा। रघुपौरुषसन्तुष्टो रघुस्तोत्रबहुप्रियाः रघुवंशनृपः पूज्यो रणमञ्जीरनूपुराः स्वाहा। रविनन्दन राजेन्द्रो रघुवंशप्रियस्तथा लोहज प्रतिमादान प्रियो लावण्य विग्रह स्वाहा। लोकचूडामणिश्चैव लक्ष्मी वाणी स्तुतप्रिया लोकरक्षो लोकशिक्षो लोकलोचनरञ्जिताः स्वाहा। लोकाध्यक्षो लोकवन्द्यो लक्ष्मणाग्रजपूजिताः वेद्यवेद्यो वज्रदेहो वज्र अंकुशधरस्तथा स्वाहा। विश्ववन्द्यो विश्वरूपाक्षो विमल अंगविराजिताः विश्वस्थो वायुसारूढ़ो विशेष सुखकारकाः स्वाहा। विश्वरूपी विश्वगोप्ता विभावसो सुतस्तथा विप्रप्रियो विप्ररूपो विप्राराधन तत्पराः स्वाहा। विशालनेत्रो विसुखो विप्रदान बहुप्रियाः विश्वसृष्टि समुद्भूतो वैश्वानर समद्युतिः स्वाहा। विष्णुर्विरंचिर विश्वेशो विश्वकर्ता विशाम्पतिः विराडाधार चक्रस्थो विश्वभुग विश्वभावनाः स्वाहा। विश्वव्यापार हेतुश्च वक्रक्रूर विवर्जिताः विश्वोद्भवो विश्वकर्मा विश्वसृष्टि विनायकाः स्वाहा। विश्वमूल निवासी च विश्वचित्र विधायकाः विश्व आधार विलासी च व्यासेन कृतपूजिताः स्वाहा। वांछितार्थप्रदायकाः विभीषण समाराध्यो विशेष सुखदायकाः स्वाहा। विषमवेष्टजनमस्थो अप्य एकादश फलप्रदाः वासवात्मज सुप्रीतो वसुधो वासवार्चिताः स्वाहा। विश्वत्राण एक निर्तो वाङ्मनोतीति विग्रह विराण मंदिर मूलस्थो बलि मुख सुखप्रदाः स्वाहा। विपासो विगतातंको विकल्प परिवर्जिताः वरिष्ठो वर्दो वन्द्यो विचित्रांगो विरोचनाः स्वाहा। शुष्कोदरः शुक्लवपुः शान्तरूपी शनिश्चराः शूलीशरण्यः शान्तश्च शिवायाम प्रियङ्कराः स्वाहा। शिवभक्तिमतां श्रेष्ठः शूलपाणि शुचिप्रियाः श्रुति स्मृति पुराणज्ञाः श्रुतिजालप्रबोधकाः स्वाहा। श्रुतिपारक संपूज्याः श्रुतिश्रवणलोलुपाः श्रुति अंतर्गत मरमज्ञाः श्रुतिष्ठ वरदायकाः स्वाहा। श्रुतिरूपाः श्रुतिपीडिताः श्रुतिक्षितफलप्रदाः शुचिश्रुताः शान्तमूर्तिः श्रुतिश्रवणकीर्तनाः स्वाहा। समीमूल निवासी च समीकृत फलप्रदाः समीकृत महाघोराः शरणागतवत्सलाः स्वाहा। समीतर स्वरूपश्च शिवमन्त्रज्ञ मुक्तिदाः शिवागमैकनिलया शिवमन्त्रजपप्रियाः स्वाहा। समीपत्रप्रियश्चैव समीपर्णसमर्चिताः सतोपनिर्धरस्तुत्याः शान्त्यादिगुणभूषिताः स्वाहा। शान्त्यादि षड्गुणोपेतः शङ्खवाद्यप्रियस्तथा श्यामरक्तज्योति शुद्धपञ्चाक्षरप्रियाः स्वाहा। श्रीहालस्य क्षेत्रवासी श्रीमान शक्तिधरस्तथा षोडशद्वै संपूर्ण लक्ष्मण षण्मुख प्रियाः स्वाहा। षड्गुणेश्वर्य संयुक्ता षडंग वर्णोज्ज्वलाः षड अक्षर स्वरूपश्च षड्चक्रो परसंस्थिताः स्वाहा। षोडशी षोडशान्तश्च षड्शक्ति व्यक्तिमूर्तिमान् षड्भावरहितश्चैव षडंग श्रुतिपारगाः स्वाहा। षड्कोणमध्यनिलया षड्शास्त्र स्मृतिपारगाः स्वर्णेन्द्र नीलमकुटाः सर्वाभीष्टप्रदायकाः स्वाहा। सर्व आत्मा सर्वदोषघनाः सर्वगर्भप्रभञ्जनाः समस्तलोकभयदाः सर्वदोषाङ्कनाशकाः स्वाहा। समस्तभक्तसुखदाः सर्वदोषनिवर्तकाः सर्वनाश क्षमा सौम्याः सर्वकलेशनिवारकाः स्वाहा। सर्व आत्मा सर्वदा तुष्टाः सर्वपीडानिवारकाः सर्वरूपी सर्वकर्मा सर्वज्ञाः सर्वकारकाः स्वाहा। सुकृति सुलभश्चैव सर्वाभीष्टफलप्रदाः सूर्य आत्मजा सदा तुष्टाः सूर्यवंशप्रदीपनाः स्वाहा। सप्तदीप अधिपश्चैव सुर असुरभयङ्कराः सर्वसंक्षोभहारी च सर्वलोकहितङ्कराः स्वाहा। सर्वोदार्य स्वभावश्च सन्तोषा सकलेष्टदाः समस्तऋषिभिस्तुत्याः समस्तगणपावृताः स्वाहा। समस्तगणसंसेव्याः सर्वारिष्टविनाशनाः सर्वसौख्यप्रदाता च सर्वव्याकुलनाशनाः स्वाहा।
सर्वसंक्षोभहारी च सर्वारिष्टफलप्रदाः सर्वव्याधिप्रशमनाः सर्वमृत्युनिवारकाः स्वाहा। सर्वानुकूलकारी च सौन्दर्ये मृदुभाषिताः सौराष्ट्रदेशोद्भवश्च स्वक्षेत्रेष्टवरप्रदाः स्वाहा। सोमयाजसमाराध्यः सीताभीष्टवरप्रदाः सुखासनोपविष्टश्च सद्यः पीडानिवारकाः स्वाहा। सौदामिनी सन्निभश्च सर्वानुलङ्घ्य शासनाः सूर्यमण्डलसञ्चारी संहारार्थनियोजिताः स्वाहा। सर्वलोकक्षयकरः सर्वारिष्टविधायकाः सर्वव्याकुलकारी च सहस्रजपसुप्रियाः स्वाहा। सुखासनोपविष्टश्च संहारार्थप्रदर्शिताः सर्वालङ्कारसंयुक्ता कृष्णगौदानसुप्रियाः स्वाहा। सुप्रसन्नाः सुरश्रेष्ठाः सुघोषाः सुखदाः सुहृद सिद्धार्थाः सिद्धसङ्कल्पाः सर्वज्ञः सर्वदा सुखी स्वाहा। सुग्रीवः सुधृतिः सारः सुकुमारः सुलोचनः सुव्यक्तः सच्चिदानन्दः सुवीरः सुजन आश्रयाः स्वाहा। हरिश्चंद्र समाराध्यो हेयोपादेय वर्जिताः हरिश्चंद्रेष्टवर्दो हंसमन्त्रादि संस्तुताः स्वाहा। हंसवाह समाराध्यो हंसवाह वरप्रदाः हृदयो हृष्टो हर्षखो हंसो हंसगतिर्हविः स्वाहा। हिरण्यवर्णो हितकर्दर्शदो हेमभूषणाः हविर्होता हंसगतिर्हंसमन्त्रादि संस्तुताः स्वाहा। हनुमद्दर्शितपदो हलधत्पूजितः सदा क्षेमदाः क्षेमकृच्छेमः क्षेत्रज्ञः क्षामवर्जिताः स्वाहा। क्षुद्रघ्नः शान्तदाः क्षेमाचितभूषा क्षमाश्रयः क्षमाधरः क्षयद्वारो नाम नमस्य सहस्रकं स्वाहा। वाक्यनेकेन वाक्यामि वाञ्छितार्थं प्रयच्छति तस्मात् सर्वप्रयत्नेन नियमेन जपे सुधिः स्वाहा। नमः कृष्णाय नीलाय चित्कण्ठनिभाय च नमः कालग्निरूपाय कृत्तन्ताय च वे नमः। अब इधर सामने से खड़े करके